प्रणेत्रीं च प्रणमामि सदा शिवां मंगलां शुभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहं सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनमितां प्रणमामि सदा उमां बिन्दस्थां बिन्धनिलयां दिव्यस्थाननिवासिनीं योगिनीं युगमातां च चण्डिकां प्रणमाम्यहं ईशानो मातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं यो इदं पठति स्तोत्रं शृणुयाद्वापि यो नरः सोमुक्तः सर्वपापेभ्यो मुदते दुर्गया सह इति कुब्जिकास्तन्त्रे दुर्गास्तोत्रं समावृतम्। ॐ